विषयः गादाधरी पक्षता प्रस्तोता प्राचार्यः राजारामशुक्लः वाराणसी। अत्र प्रतिपाद्यांशाः एवं सन्ति। प्रथमतः उपोद्घातः, अनन्तरं प्रथमसूत्रविवरणं न्यायशास्त्रस्य, अपवर्गः परमपुरुषार्थः इति प्रतिपादनम्, अनन्तरं प्रमाणानां मध्ये अनुमानप्रमाणविषयः, तत्परिकरे पक्षधर्मता, तद्विषये मणिकारवाक्यविचारः प्रस्तूयते। अत्र मतभेदाः, पूर्वपक्षोपन्यासः, लक्षणस्य दलकृत्यं, तत्र आक्षेपश्च प्रस्तूयते। अनन्तरं शङ्का तत्परिहारार्थं परिष्कारक्रमाः उपन्यस्यन्ते। एवं पूर्वपक्षलक्षण उपसंहारः, तत्खण्डनं, सिद्धान्तलक्षणञ्च क्रमशः प्रस्तूयते। सिद्धान्तलक्षणस्य युक्तिरपि प्रदर्श्यते। अनन्तरं नव्यमतं, तत्र शङ्कापरिहारौ च प्रस्तूयन्ते।